हरिः ओम्। नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः पञ्चमं दिनं भवद्भ्यः सर्वेभ्यः स्वागतम्। वयं गतकक्षायां वा पूर्वतनकक्षायां वयं रामशब्दस्य निष्पत्तिं वयं दृष्टवन्तः। यथा रामः, राम प्लस् सु पुनः रामः इति अन्तिमं रूपं तत्र भवति इति। तत्र बहूनि सूत्राणि विभिन्नेभ्यः अधिकारेभ्यः अध्यायेभ्यः तत्र सूत्राणि आगच्छन्ति, ते कार्यं कुर्वन्ति इति वयं दृष्टवन्तः। तथैव तत्र भवति इति शब्दस्य अपि तादृशमेव दृष्टवन्तः। एवं सर्वशब्दस्य अपि निष्पत्तौ बहूनां सूत्राणां तत्र प्रसङ्गः तत्र भवति इति अस्माभिः ज्ञातव्यम्। अतः अष्टाध्याय्यां सूत्रक्रमः अत्र निष्पत्ति अनुकूलः क्रमः नास्ति। अत्र यदि रामशब्दं निष्पादयितुम् इच्छामः तदानीं तत्र प्रयुक्तानां सूत्राणां सर्वेषां उपस्थापनम् एकत्र एव न भवति। अत्र विभिन्न अध्यायेभ्यः सूत्राणि तत्र प्रवर्तन्ते इति ज्ञातव्यम्। तर्हि तत्र कथं वयम् अध्येतुं वयं शक्नुमः? अत्र अष्टाध्यायी वा भवतु अथवा पाणिनीयव्याकरणं भवतु, तत्र पाणिनीयव्याकरणस्य अध्ययनं वयं कथं कुर्मः इत्युक्ते तत्र मार्गद्वयं तत्र भवति। तत्र एकः क्रमः भवति अष्टाध्यायी क्रमेण सूत्र अध्ययनम् इति एकः क्रमः। तत्र प्रथमसूत्रादारभ्य वृद्धिरादेश् इत्यतः अष्टमाध्यायस्य चतुर्थपादस्य अन्तिमसूत्रम् आ पर्यन्तं क्रमेण सूत्राणाम् अध्ययनं कुर्मः। प्रतिसूत्रं तस्य अर्थं वयम् अवगच्छामः। पुनः अन्ते वयं रामशब्दः कथं निष्पादितः भवति इति ज्ञातुं शक्नुमः। अतः प्रथमः मार्गः कः? साक्षात् अष्टाध्यायी क्रमेण वयं पठनं कुर्मः। अतः अत्र किं भवति, कदाचित् सूत्रस्य लक्षणम् एकमस्ति, सर्वतोमुखम् इति। अत्र कः अर्थः? एकमेव सूत्रं सर्वत्र तस्य कार्यं यावत् शक्यं तावत् विस्तारेण तस्य कार्यं भवति इति वयं ज्ञातवन्तः। अतः यदि वयम् अष्टाध्यायी क्रमेण वयं पठामः, एकं सूत्रं स्वीकुर्मः चेत् तस्य सूत्रस्य प्रसङ्गः यत्र यत्र भवति तत्सर्वं वयं तस्मिन् सूत्रे वयं पठामः। अत्र सूत्रस्य सम्पूर्णः अर्थः सर्वप्रसङ्गेषु तस्य सूत्रस्य प्रवृत्तिः कथं भवति सर्वमपि अस्मिन् क्रमे वयं पठिष्यामः। अयमेकः क्रमः। अत्र कः क्लेशः इत्युक्ते प्रक्रिया ज्ञानं तु तेन सुलभेन न लभ्यते। उदाहरणं रामशब्दनिष्पादने बहूनि सूत्राणि भिन्नभिन्न अध्यायतः भवन्ति, परन्तु क्रमशः वयं गच्छामः चेत् तदानीं तत्र समाससूत्राणि अपि मध्ये आगच्छन्ति, तद्धितसूत्राणि अपि मध्ये आगच्छन्ति, पुनः कृदन्तसूत्राणि अपि मध्ये आगच्छन्ति, तिङन्तसूत्राणि अपि मध्ये आगच्छन्ति। तत्सर्वम् अस्माभिः पठनीयमेव भवति अस्मिन् क्रमे। किमर्थम्? अष्टाध्यायीक्रमेण वयं पठामः। तत्सर्वं पठित्वा यदि अन्तिमसूत्रम् आ इति वयं पठामः तदानीं ज्ञातुं शक्नुमः अत्र रामशब्दनिष्पत्तौ इमानि सूत्राणि तत्र प्रभवन्ति, अतः तेन रामशब्दस्य निष्पत्तिं कर्तुं शक्नुमः। अत्र अयं पक्षः, अत्र एतादृशः क्रमः अष्टाध्यायी क्रमः प्राचीनवैयाकरणानाम् एव क्रमः आसीत्। अत्र अध्ययनक्रमे क्रमद्वयं भवति, पक्षद्वयं भवति। प्राचीनवैयाकरणक्रमः इति एकः, अपरः तु नव्यव्याकरणक्रमः अध्ययनक्रमः इति वर्तते। अत्र प्राचीनक्रमे साक्षात् ते किं कुर्वन्ति, साक्षात् अष्टाध्यायीम् उद्घाट्य प्रथमं सर्वेषां सूत्राणां कण्ठस्थीं कुर्वन्ति बाल्यकाले। अनन्तरं प्रतिसूत्रम् अन्तः गत्वा सूत्रस्य सम्पूर्ण अध्ययनं कुर्वन्ति। इत्युक्ते उदाहरणमेकं स्वीकुर्मः, विसर्गः इति स्वीकुर्मः चेत् तत्र रामः इत्यत्रापि विसर्गः भवति। अत्र सुबन्तप्रक्रियायामपि विसर्गः भवति। पुनः पठतः इति भवतः इत्यत्र प्रथमा द्विवचनरूपे अपि तत्र विसर्गः भवति। पुनः कदाचित् समासे मध्ये अपि विसर्गः भवति। एवं
परन्तु प्रायशः तत्र एकमेव सूत्रं सर्वत्रापि कार्यं कुर्यात्, परन्तु अत्र किं भवति, सर्वस्य अपि अध्ययनम् अस्माभिः अत्र क्रियते। यदि अष्टाध्यायीक्रमेण वयं गच्छामः तदानीं विसर्ग सूत्रं स्वीकुर्मः चेत् तत्र सुबन्तप्रक्रियायां कथं विसर्गः भवति, तिङन्तप्रक्रियायां कथं विसर्गः भवति, समासप्रक्रियायां कथं विसर्गः भवति, तत्सर्वम् अत्र पठनीयं भवति। अत्र अपरः क्रमः वर्तते, तस्मिन् क्रमे प्रक्रियानुगुणम् अध्ययनं तत्र भवति। तत्र सम्पूर्ण अष्टाध्याय्याः अध्ययनं क्रमेण न भवति, परन्तु प्रक्रियां वयं स्वीकुर्मः। उदाहरणं रामशब्दनिष्पत्त्यार्थं काचन प्रक्रिया भवति, तां प्रक्रियां स्वीकृत्य तस्यां प्रक्रियायां प्रयुज्यमानानाम् एव सूत्राणां वयं प्रथमम् अध्ययनं कुर्मः। पुनः भवति इति क्रियापदं स्वीकुर्मः, पुनः भवति इति क्रियापदस्य प्रक्रिया का अस्ति वयं पश्यामः। तस्यां प्रक्रियायां कानि सूत्राणि परिवर्तन्ते इति दृष्ट्वा तेषामेव प्रथमम् अध्ययनं कुर्मः। यदि भवति इत्यस्य अध्ययनं कृतं तदनन्तरं विशिष्ट क्रियापदानाम् अध्ययनं कुर्मः। यथा करोति इति स्वीकुर्मः, पुनः करोति इत्यत्र कानि सूत्राणि परिवर्तन्ते, तत्र भवति इत्यतः अत्र केषां सूत्राणां भेदः वर्तते, तत्सर्वम् अत्र पठिष्यामः। पुनः यदि करोति इति समाप्तं पुनः भिन्न रूपं भुङ्क्ते इति स्वीकुर्मः, पुनः भुङ्क्ते इति रूपसिद्धिः कथं भवति, एवं तत्र प्रक्रियानुसारं वयं सूत्राणाम् अध्ययनम् अत्र अस्मिन् पक्षे क्रियते। अत्र एकः पक्षः सम्पूर्ण अष्टाध्याय्याः अध्ययनं क्रमेण भवति, अपरत्र सम्पूर्ण अष्टाध्याय्याः एव पठनं प्रक्रिया अनुगुणं तत्र प्रक्रियाशः तत्र अध्ययनं भवति इति द्वितीयः पक्षः। अत्र प्रक्रियानुसारं सूत्रार्थः प्रासङ्गिकः भवति। उदाहरणं यदि रामशब्दनिष्पत्तिं वयं पश्यामः तदानीं विसर्गसूत्रस्य प्रवृत्तिः तत्र भवति, अतः एव रामः इति विसर्गः अन्ते भवति। तत्र विसर्गसूत्राणाम् अध्ययनसमये केवलं रामशब्दनिष्पत्त्यर्थं तत् सूत्रं कीदृशं कार्यं करोति इत्येव तत्र अस्माभिः पठ्यते। परन्तु तत्सूत्रं प्रायशः भवतः इत्यत्रापि विसर्ग निष्पत्त्यर्थं प्रयुज्येत, परन्तु अत्र प्रक्रिया अनुगुणं वयं गच्छामः इति कारणेन रामशब्दे तत्सूत्रं कीदृशं कार्यं करोति, अतः तत्र विसर्गः भवति इति ज्ञायते। अतः एव अत्र प्रासङ्गिकः इति उच्यते। अत्र सूत्रस्य अर्थः प्रासङ्गिकः अर्थः एव अत्र अस्माभिः पठ्यते। पुनः यदि भवति, भवतः, भवन्ति एतानि क्रियापदानि निष्पाद्यन्ते तदानीं तत्र पुनः क्रियापदेषु विसर्गज्ञानं तत्र भवति। परन्तु अत्र प्रथमपक्षे तथा नास्ति। यदि विसर्गसूत्रं स्वीकुर्मः चेत् सर्वत्र अपि सर्वप्रसङ्गेषु अपि विसर्गसूत्रस्य कीदृशी प्रवृत्तिः भवति तत्सर्वम् अत्र ज्ञास्यते, परन्तु अत्र प्रक्रियानुगुणं तत्र वयं ज्ञास्यामः। अग्रे पुनः प्रक्रियानुगुणं वयं पठामः इति कारणेन तत्र सरलता अपि तत्र भवति। अस्तु, इदानीम् अत्र इफ् यु वाण्ट् टु कम्पेर् इट् इन् अ वेरि easier way, if you want to learn ABCD all 26 alphabets, there are two ways. Either you can memorize all 26 alphabets A to Z, and then you start learning words one by one. That's the first paksha here. The second paksha is we will never memorize or we will never learn ABCD in the order. We'll just start looking at the direct words like apple we'll take, and we'll learn the letters what is there in that apple. A, P, L, E, 4 letters. P is doubled. So only 4 letters we learn. And next when we learn ball, we learn the letter B. Because A and L is already covered in the previous word, so we learn another additional letter B there. And when we learn cat, we learn again C and T. So like that, we directly go with the prayogas in the second paksha, and we learn the underlying sutras of that prakriya. In the first paksha, it is we go in the krama. A student has to memorize first A to Z without knowing or asking any question why they are memorizing. But maybe they will learn later why they have memorized. Even this first paksha is the paddhati or riti for most of the traditional studies, even Veda Adhyayanam also. Without asking any questions, you just need to memorize all the mantras in the same pattern like Ganapatha and Padapatha and all the riti for many years, maybe around 10 years, without asking any question. They will not even discuss what's the meaning inside, and you just have to memorize everything in the same krama and do the abhyasa again and again.
And once you are strong with the basic things, then you go and read one by one. That's the first paksha. Second paksha is where you learn the mantras on need basis. The same thing here, on need basis we are going to learn the sutras. So there are two pakshas like this. So अत्र प्रथमः पक्षः उच्यते यथोद्देश्य पक्षः. अत्र यथा पाणिनिना उपदिष्टं तस्मिन्नेव क्रमे अध्ययनं क्रियते. अत्र काशिका क्रमः इत्यपि अस्य अपरं नाम वर्तते. अत्र कार्यकालपक्षः इति अपरः पक्षः, तस्य अपरं नाम वर्तते कौमुदीक्रमः इति. किमर्थं काशिकाक्रमः इति उच्यते? तत्र काशिका इति प्रसिद्धा वृत्तिः तत्र वर्तते. प्रायशः ये अत्र अस्मिन् पक्षे अध्ययनं कुर्वन्ति ते सर्वे अत्र काशिकाग्रन्थम् अधिकृत्य अध्ययनं ते कुर्वन्ति. अतः काशिकाक्रमः इति उच्यते. अत्र कार्यकालपक्षे ये तत्र सन्ति ते सर्वे प्रायशः सर्वे अपि सिद्धान्तकौमुदीम् अधिकृत्य ते अध्ययनं कुर्वन्ति. अतः एव अत्र कौमुदीक्रमः इति उच्यते. तत्र पुनः काशिका एकः एव ग्रन्थः अस्मिन् पक्षे नास्ति, तथैव अत्रापि कौमुदी इति एकः ग्रन्थः एव नास्ति. तत्र पुनः ग्रन्थाः बहवः सन्ति, परन्तु अत्र प्रसिद्धः ग्रन्थः अत्र कौमुदी भवति, अत्र काशिका भवति. अतः अत्र काशिका इति वामनजयादित्यौ लिखितवन्तौ काशिकाम् इति ग्रन्थम्. अनन्तरं न्यासः इति काशिकायाः व्याख्या अपि वर्तते. पुनः पदमञ्जरी इति पुनः अपरा व्याख्या अपि वर्तते. पुनः अत्र कौमुदीपक्षे वयं पश्यामः चेत् तत्र वैयाकरणसिद्धान्तकौमुदी इति मूलग्रन्थः तत्र भवति. पुनः तत्र बालमनोरमा इति सिद्धान्तकौमुद्याः व्याख्या वर्तते. पुनः तत्त्वबोधिनी, बालमनोरमा, प्रौढमनोरमा एताः तत्र सिद्धान्तकौमुद्याः व्याख्याः तत्र भवन्ति. पुनः लघुशब्देन्दुशेखरः, पुनः लघुसिद्धान्तकौमुदी अपि अत्रैव तत्र भवति. अत्र यः ग्रन्थः इदानीम् अस्माभिः पठिष्यमाणः भवति सः ग्रन्थः लघुसिद्धान्तकौमुदी. अत्र कार्यकालपक्षे अत्र कौमुदीक्रमे एव सः ग्रन्थः भवति. अतः अस्मिन् अध्ययनक्रमे सम्पूर्ण अष्टाध्याय्याः पठनं क्रमेण न भवति, प्रक्रियानुसारम् अस्माभिः अध्ययनं क्रियते इति ज्ञातव्यम्. So this is very important because we randomly hear lot of books, name of the books, and a lot of different names we hear when we start the Vyakarna studies. If you say if you say the Ashtadhyayi classes, if you say Bhashya classes, and if you say Kaumudi classes, if you say Kashika classes, so we should identify where this actually come, on which style of Adhyayana Krama it is. Because few people they may like going in the same order as in Ashtadhyayi, few they like to go in the Prakriya Krama. But either ways, the overall objective is the same. We will be learning entire Ashtadhyayi at some point. But here in the first Krama, to derive the Rama Shabda, you need to wait till complete Ashtadhyayi Adhyayanam happens. Only then you will be able to derive all the Shabdas. But in the second Krama, we take directly Rama Shabda and we learn all the sutras related to Rama Shabda and move on to the next one. That's the second Paksha. So it is there is nothing like this is great or that is great, but both have their own pros and cons. But my personal opinion is we can start with the second one, and once you get into middle or maybe once you complete 50-70% of that, you can start doing the first Krama also in parallel. So that way you will get complete knowledge and overall Vyakarna Shastra. So here in this session we are going to learn this Prakriya Krama only we are going to learn. So we are not going to go in the Ashtadhyayi Krama. अस्तु, इदानीं तत्र केचन वृत्तिग्रन्थाः अपि सन्ति. वृत्तिग्रन्थाः इत्युक्ते अष्टाध्यायी क्रमेण व्याख्या कृता वर्तते तेषु ग्रन्थेषु. अत्र पुनः तत्र लक्षणं वर्तते, पदच्छेदः तत्र भवन्ति. वृत्तिग्रन्थेषु पदच्छेदः भवति, पदार्थोक्तिः भवति, विग्रहः भवति, वाक्ययोजना भवति, पूर्वपक्षसमाधानं, व्याख्यानं तत्सर्वं तत्र भवति. एतदेव तत्र भाष्यस्यापि लक्षणं वयं दृष्टवन्तः. तादृशानि एव लक्षणानि तत्र वृत्तिग्रन्थस्य अपि भवन्ति. अत्र इमे आचार्याः भवन्ति, वृत्तिग्रन्थकाराः इमे भवन्ति. तत्र श्वभूतिः, व्याडिः, कूणिः, मधुरः, वररुचिः,
अत्र वररुचिः नाकात्यायनः, अनन्तरं देवनन्दी, चुल्लिभट्टिः एवं बहवः वैयाकरणाः वृत्तिग्रन्थान् लिखितवन्तः। तत्र न एकः एव वृत्तिग्रन्थः इति वक्तुं न शक्यते। तत्र प्रसिद्धः ग्रन्थः इत्युक्ते काशिकाग् इति ग्रन्थः उच्यते। अत्र प्रायशः केचन वदन्ति काशीप्रदेशे तत्र काशिकायाः अध्ययनं भवति इति, परन्तु सः ग्रन्थः इदानीं सर्वत्र प्रसिद्धः एव वर्तते। अत्र यथोद्देशपक्षे सः ग्रन्थः प्रसिद्धः वर्तते। अस्य ग्रन्थस्य द्वौ कर्तारौ भवतः, तत्र जयादित्यः इति एकः, वामनः इति अपरः। अत्र अग्रे पुनः प्रक्रियाग्रन्थाः इति स्वीकुर्मः चेत् तत्र पुनः बहवः ग्रन्थाः तत्र भवन्ति। रूपावतारः इति आदिमः ग्रन्थः भवति, तत् पश्चादेव अपरे ग्रन्थाः आगताः। अत्र प्रक्रियारत्नं, रूपमाला, अनन्तरं प्रक्रियाकौमुदी, पुनः तत्र सिद्धान्तकौमुदी, पुनः कौमुदी आधारेण तत्र बह्व्यः व्याख्याः अपि लिखिताः सन्ति, यथा प्रौढमनोरमा, तत्त्वबोधिनी, सुखबोधिनी एवम्। अत्र एव तत्र लघुसिद्धान्तकौमुदी अपि अत्र एव भवति। अत्र लघुसिद्धान्तकौमुदीकारः श्री वरदराजाचार्यः इति उच्यते। इदानीं पुनः सिद्धान्तकौमुद्याः लघुपरिचयं वयं प्राप्नुमः अद्य। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।